हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 31तमं दिनम्। अस्तु, द्वितीयाध्यायस्य 44तमः श्लोकः। भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते। अत्र पदच्छेदः भोगैश्वर्यप्रसक्तानां तया अपहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते. I think literal meaning is straightforward if you know the background. अत्र अन्वयः अत्र पदपरिचयः भोगैश्वर्यप्रसक्तानां भोगश्च ऐश्वर्यं च भोगैश्वर्ये तयोः प्रसक्तिः येषाम् इति भोगैश्वर्यप्रसक्ताः तेषामिति भोगैश्वर्यप्रसक्तानाम्। अनन्तरं तया इत्येतद् पूर्वतनश्लोकात् तद् वाक् इत्यस्य विशेषणम्। अत्र तया वाचा अत्र कीदृश्या वाचा इति पृच्छामः चेत् नान्यदस्ति एतत् सर्वम् अस्माभिः दृष्टं खलु तत्सर्वं तादृश्या वाचा तया वाचा इति तया अत्र अपहृतचेतसाम् अपहृतं चेतः यस्य सः अपहृतचेताः तेषाम् इति अपहृतचेतसाम्। ततः परं व्यवसायात्मिका बुद्धिः अस्माभिः दृष्टं समाधौ न विधीयते। समाधिः तस्य सप्तमी एकवचने समाधौ। अत्र समाधि शब्दस्य अर्थः अन्तःकरणम् इति अर्थः, मनः इति अर्थः। अत्र समाधिः इत्येतत् पुनः तत्र ज्ञानयोगमार्गे विद्यमाना अवस्था अत्र न उच्यते। अत्र समाधिः नाम मनः इति अर्थः। अत्र मनसि इति अर्थः स्वीकरणीयम् अथवा अन्तःकरणे इति अर्थः अत्र भवति। अस्तु, अत्र अन्वयं पश्यामः चेत् तया अपहृतचेतसां भोगैश्वर्यप्रसक्तानाम् अव्यवसायिनां बुद्धिः इत्युक्ते व्यवसायात्मिका बुद्धिः मनसि न भवति इति अर्थः. So they will not have the vyavasayatmika buddhi. That's the very straightforward answer. Who will not have? Taya pushpitaya vacha apahruta chetasaha punaha bhogaishwarya prasaktaha ye santi tesham vyavasayatmika buddhihi manasi na vidhiyate. So they will not have the vyavasayatmika buddhi. That means they will not have eka buddhi. So basically it's also talking about the ekagrata. So they will not have ekagrata because they run behind the desires. They keep doing something and they run behind the desires and they will not have single buddhi. That is vyavasayatmika buddhi they will not have at the end. So this is the phalam if you follow the pure karma kandam. And atra apahruta chetasa naam their buddhi bhalam nashtam jatam. Katham nashtam? Taya vacha, taya pushpataya vacha. So those very attractive words, because of them they lost their chetaha, they lost their mind. And bhogaishwarya prasaktana. And why did they lose? Because they are interested in the bhoga and aishwarya. They are interested in the wealth and the power. Because of that, they listen to all the sugar-coated words and they lost their minds. So for them, there is no single buddhi for them. So this is the problem. That's what it is trying to highlight. Atra vishyaha. अत्र व्याख्यानं पश्यामः चेत् भोगैश्वर्यप्रसक्तानां भोगः कर्तव्यः भोगः कर्तव्यः ऐश्वर्यं च इति भोगैश्वर्ययोः एव प्रणयवतां तदात्मभूतानां तया क्रियाविशेषबहुलया वाचा अपहृतचेतसाम् इत्युक्ते आच्छादितविवेकप्रज्ञानां व्यवसायात्मिका नाम सांख्ये योगे वा बुद्धिः
समाधौ समाधीयते अस्मिन्, तत्र समाधौ इत्यस्य समाधीयते अस्मिन् पुरुषोपभोगाय सर्वम् इति समाधिः। अन्तःकरणम् इति तत्र अर्थः। बुद्धिः तस्मिन् समाधौ न विधीयते। कीदृशी बुद्धिः तस्मिन् समाधौ न विधीयते? अत्र व्यवसायात्मिका तन्नाम सांख्ये योगे वा बुद्धिः तेषां न विधीयते। इत्युक्ते ज्ञानयोगमार्गे तेषां बुद्धिः न भवति इति तत्र तात्पर्यं, न भवति इति अर्थः। ये एवं विवेकबुद्धिरहिताः तेषां कामात्मनां यत् फलं तदाह. So it is a Purva Pitika for one. So what is the phalam they get? That is discussed in the next shloka. So that's what it is. So atra avagamete manye. So this completes the 4 shlokas, and tatparyam is very simple. Atra karma kanda uktani karmani mukhyani eva arambhe, parantu tadeva antyam nasti, tasmat paramapi anyad asti इति अस्माभिः ज्ञातव्यम्। तत् ज्ञात्वा एव अस्माभिः तस्मात् बहिरागन्तुं शक्यते इति तत्र प्रथमम्। That is all for today. Thank you all for watching this video online. If you have any questions or suggestions, please post them on the comment section below. And if you like this video, please like and share this video with others. धन्यवादः. वयं पुनः मिलिष्यामः.